समः समविभक्ताङ्गः। समः समविभक्ताङ्गः। समः समविभक्ताङ्गः। स्निग्धवर्णप्रतापवान्। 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 पीनवक्षा विशालाक्षः। पीनवक्षा विशालाक्षः। पीनवक्षा विशालाक्षः। लक्ष्मीवान् शुभलक्षणः। लक्ष्मीवान् शुभलक्षणः। लक्ष्मीवान् शुभलक्षणः। धर्मज्ञः सत्यसन्धश्च। धर्मज्ञः सत्यसन्धश्च। धर्मज्ञः सत्यसन्धश्च। प्रजानां च हिते रतः। प्रजानां च हिते रतः। प्रजानां च हिते रतः। यशस्वी ज्ञानसम्पन्नः। यशस्वी ज्ञानसम्पन्नः। यशस्वी ज्ञानसम्पन्नः। शुचिर्वश्यः समाधिमान्। शुचिर्वश्यः समाधिमान्। शुचिर्वश्यः समाधिमान्। प्रजापति समश्रीमान्। प्रजापति समश्रीमान्। प्रजापति समश्रीमान्। धाता रिपुनिषूदनः। धाता रिपुनिषूदनः। धाता रिपुनिषूदनः। रक्षिता जीवलोकस्य। रक्षिता जीवलोकस्य। रक्षिता जीवलोकस्य। धर्मस्य परिरक्षिता। धर्मस्य परिरक्षिता। धर्मस्य परिरक्षिता। रक्षिता स्वस्य धर्मस्य। रक्षिता स्वस्य धर्मस्य। रक्षिता स्वस्य धर्मस्य। स्वजनस्य च रक्षिता। स्वजनस्य च रक्षिता। स्वजनस्य च रक्षिता। वेदवेदाङ्गतत्त्वज्ञो। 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 धनुर्वेदे च निष्ठितः। धनुर्वेदे च निष्ठितः। धनुर्वेदे च निष्ठितः। सर्वशास्त्रार्थतत्त्वज्ञः। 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 स्मृतिमान् प्रतिभानवान्। स्मृतिमान् प्रतिभानवान्। स्मृतिमान् प्रतिभानवान्। सर्वलोकप्रियः साधुः। सर्वलोकप्रियः साधुः। सर्वलोकप्रियः साधुः। अदीनात्मा विचक्षणः। अदीनात्मा विचक्षणः। अदीनात्मा विचक्षणः।